चलतुङ्गशृङ्गविहरन् मातङ्गभङ्गीभूतो दुर्दैवातपतापतप्तमनसां कादम्बिनी कन्दलः पादाम्भोरुहरक्तभक्तजनता कारुण्यपाथो निधिर् यः सोऽयं जगदीश्वरो वितनुतां श्रेयांसि भूयांसि नः। सर्वेभ्यो नमो नमः। स्वागतम् अभिनन्दनम्। अद्य आलोचनायाः विषयः रसनिष्पत्तिः। रसनिष्पत्तिः कथं भवति तद्विषये भरतमुनिना एकं सूत्रं प्रणीतं। विभावानुभावव्यभिचारिभावसंयोगात् रसनिष्पत्तिः। अत्र सूत्रस्थ संयोगात् निष्पत्तिः इति पदद्वयम् अवलम्ब्य चत्वारः व्याख्याकाराः स्व अभिमतं प्रकटयन्ति। तत्र रसनिष्पत्तिः रसः नाम कः? रस्यते आस्वाद्यते इति रसः। रसास्वादधातुः रसशब्दस्य निष्पन्नः। अयं शब्दः बहु प्राचीनकालादपि प्रयुक्तः दृश्यते। यथा ऋग्वेदे दधानो कलशी रसः। अत्र सोमरसस्यार्थे रसशब्दस्य प्रयोगः। तथैव तैत्तरीयोपनिषदि आनन्दवल्याम् अपि आनन्दार्थे रसस्य प्रयोगः दृश्यते। रसो वै सः। रसं हि एव अयम् आनन्दी भवति जन्तुः इति प्रयुक्तमस्ति। एवं प्रकारेण रसस्य प्रयोगः अवलोक्यते। अतः रसस्य निष्पत्तिर्नाम निशेषेण पदगतौ धातोः क्तेन प्रत्ययेन निष्पन्नोऽयं पदं निष्पत्तिः। निशेषेण प्राप्तिः लाभः अनुभूतिः। निशेषेण इत्युक्ते समाप्तेन बाह्यज्ञान समापनानन्तरम् एव यः आनन्दः अनुभूयते सैव आनन्दः अलौकिक आनन्दः, सैव आनन्दः ब्रह्मानन्दतुल्यः, सैव आनन्दः चमत्कारः। अतः निशेषेण निशेषजाड्यापहा निशेषशब्दस्य प्रयोगः तत्र दृश्यते। अतः संपूर्ण विगलित विद्यांतरमानन्दः इति मम्मट भाषायां विगलित विद्यांतरमानन्दः बाह्यज्ञानशून्यतया यदा सामाजिकः मंचे नाटकं पश्यति तदा विशिष्टज्ञानं विस्मृत्य स्वस्य ज्ञानं विस्मृत्य बाह्यज्ञानानि विस्मृत्य संपूर्ण नाटके निमग्नः भवति। तदनन्तरं ततः यदा सामाजिकाः निमग्नाः भवन्ति तदा सर्वं बाह्यज्ञानानामपि विनाशः भवेत्। अतः तदा एव रसस्य अनुभूतिः स्यात् इति कृत्वा रसनिष्पत्तिः भवेत्। निष्पत्तिः सम्प्रति विचारयामः के आचार्याः कथं तेषां मतं केन प्रकारेण उपस्थापयन्ति। तत्र
चत्वारः व्याख्याकाराः सन्ति। तेषु व्याख्यातृषु प्रथमो व्याख्याकारः भवति भट्टलुल्लटः। सः मीमांसकः अभिधावादी च। तस्य मतं यत् संयोगात् इत्युक्ते स्थायिभावेन साकं विभाव अनुभाव व्यभिचारिभावानां यः सम्बन्धः सैव सम्बन्धः उत्पाद्य उत्पादक भाव सम्बन्धः। तस्मात् सम्बन्धात् रसस्य निष्पत्तिर्नाम उत्पत्तिः स्यात्। अतः अयम् उत्पत्तिवादी इत्युच्यते। तत्र सूत्रस्थ यद्यपि सूत्रे स्थायीभावस्य उल्लेखः नास्ति, परन्तु भरतमुनिनापि स्वीकृतं यत् स्थायीभावः विभावानुभाव व्यभिचारि भावेभ्यः पृथक् न इति कृत्वा तत्र उल्लेखः तेन न कृतः। विभाव अनुभाव व्यभिचारिभावानां स्थायीभावानां स्थायीभावेन साकं संयोगः स्यात्, सम्बन्धः स्यात्। ततः तत्र अभिधावादी भट्टलुल्लटः स वदति यत् यथा एकः बाणः कवचं निर्भिद्य शरीरं प्रविश्य प्राणान् हरति नयति, तथैव एका एव शक्तिः अभिधाशक्तिः समस्तानर्थान् अवगमयितुं समर्था भवति। अतः अयम् अभिधावादी इत्युच्यते। अस्य मते रसः न नटेषु न सामाजिकेषु अपितु अनुकार्ये रामादिषु च इति कृत्वा अस्मिन् सिद्धान्ते अरुचिर्जायते मम्मटस्य। तदनन्तरम् अनुमितिवादी भवति श्रीशङ्कुकः। अयं तु तार्किकः। तस्य मते संयोगात् इत्युक्ते अनुमाप्य अनुमापक भाव संयोगात् सम्बन्धात् निष्पत्तिः इत्युक्ते अनुमितिः भवेत्। अर्थात् विभावानुभाव व्यभिचारिभावानां स्थायीभावेन साकं यः सम्बन्धः स्यात् स एव सम्बन्धः भवति अनुमाप्य अनुमापक भाव सम्बन्धः। तस्मात् सम्बन्धात् रसस्य निष्पत्तिर्नाम रसस्य अनुमितिर्जायते। कथं जायते? यथा पर्वते धूमं दृष्ट्वा अयं पर्वतोऽयं पर्वतोऽयं अग्निमान् इति अनुमीयते, तथैव रामं विलोक्य मंचे कृत्रिमं रामं विलोक्य अयं रामः सम्यक् मिथ्या संशय सदृश्यातिरिक्त ज्ञानबलात् विमुक्तः सन्तः अयं रामः इति अनुमीय तत्र रसस्य अनुमितिः जायते इति श्रीशङ्कुकस्य मतम्। अत्र मम्मटस्य अरुचिः एतदर्थं यतः प्रत्यक्षज्ञानस्य तथैव आनन्दः परोक्षज्ञानस्य तथैव आनन्दो न जायते यथा प्रत्यक्षज्ञानेन। तदनन्तरं भट्टनायकः, अयं तु सांख्याचार्यः। भट्टनायकः भुक्तिवादी च। अस्य मतेन व्यापारत्रयं स्वीकृतम्। अस्य मतेन संयोगात् इत्युक्ते भोज्य भोजक भाव सम्बन्धात्
निष्पत्तिः इत्युक्ते भुक्तिः जायते। अर्थात् स्थायीभावेन साकं विभावानुभाव व्यभिचारिभावानां भोज्यभोजकभावसम्बन्धात् रसस्य निष्पत्तिर्नाम भुक्तिर्भवति। अतः कथं भवति? अनेन अनेन प्रतिपादितं यत् व्यापारत्रयं वर्तते। एकः विधव्यापारः, द्वितीयः भावकत्वव्यापारः, तृतीयः भोजकत्वव्यापारः। अभिधव्यापारेण सर्वादौ साधारणज्ञानं भवति। अनन्तरं भावकत्वव्यापारेण व्यभावादयः स्थयभावादयश्च साधारणीकृताः भवन्ति। अर्थात् मम न मम परस्य न परस्येति बन्धनात् विमुक्ताः सन्तः साधारणीकृताः भवन्ति। ततः भोजकत्वव्यापारेण स्थायीभावः रसस्य भुक्तिः भवति। स्थायीभावः रसरूपेण भुज्यते। अतः भट्टनायकस्य परिकल्पना अपि संपूर्ण भिन्ना एव। इमां परिकल्पनां समाश्रित्य अभिनवगुप्तः स्वमतं पुनः विस्तारयति यत् तत्र सूत्रस्थसंयोगात् इत्युक्ते व्यङ्ग्यव्यञ्जकभावसम्बन्धः। तस्मात् व्यङ्ग्यव्यञ्जकभावसम्बन्धात् निष्पत्तिर्नाम अभिव्यक्तिः भवति। अर्थात् स्थायीभावेन साकं विभावानुभाव व्यभिचारिभावानां यः सम्बन्धः स तु सम्बन्धः व्यङ्ग्यव्यञ्जकभावसम्बन्धः। तस्मात् सम्बन्धात् रसस्य अभिव्यक्तिर्जायते, न तो उत्पत्तिः, न तो अनुमितिः, न तो भुक्तिः, अपि तु अभिव्यक्तिर्जायते। यथा जल स्पर्शेन अर्थात जलबिन्दुपातेन मृत्तिकातः गन्धस्य उत्पत्तिर्जायते, गन्धस्य अभिव्यक्तिर्जायते, तथैव रसस्य अभिव्यक्तिर्जायते, परिप्रकाशो जायते। अतः अयम् अभिव्यक्तिवादी इति कथ्यते। एवं प्रकारेण चत्वाराः व्याख्याकाराः स्वमतं यद्यपि सविस्तरेण प्रयच्छन्ति, परन्तु अत्र स्वल्पसमयाभ्यन्तरे समासेन मया अत्र उपस्थापितम्। अतः सर्वेभ्यो धन्यवादाः, नमस्काराः। जयतु संस्कृतं, जयतु भारतम्।